सौराष्ट्रदेशे विशतीतिराम्ये ज्योतिर्मयम् चन्द्रकलावतंसम् भक्तिप्रदानाय कृपावतीनाम् तमसोमनाथम् शरणाम् प्रपद्ये बाबा श्री सोमनाथाय नमः। श्रीशैलशृङ्गे विबोधादिसङ्गे तिलार्दितुङ्गे विमुदावसन्तम् तमार्जुनमालिकपूर्वमेकम् नमामि संसारसमुद्रसेतुम् बाबा श्री मल्लिकार्जुनाय नमः। ॐ अवन्तिकायाम् विहतावतारम् भक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थम् वन्दे महाकालमहाश्वरेशम् बाबा श्री महाकालेश्वराय नमः। ॐ कावेरिकानर्मदयोपवित्रे समागमे सा जनतारणाय सदैविमान्द्रा त्रिपदे वसन्त ओंकारमेशम् शिवमेकमीडे बाबा श्री ओंकारेश्वराय नमः। पूर्वोत्तरे प्रज्वलकानिधाने सदा वसन्तम् गिरिजासमेतम् सुरासुराराधितपादिपदिमम् श्रीवेद्यनाथम् शरणम् प्रपद्ये बाबा श्री वैद्यनाथाय नमः। ॐ यामे सदङ्गे नगरे तिराम्ये विभूषिताङ्गा विवधेश्च भोगे सदिभक्तिमुक्तिम् प्रथमीष्टमेकम् श्रीनागनाथम् शरणम् प्रपद्ये बाबा श्री नागनाथाय नमः। ॐ श्री महादीपार्श्वे च तटे रमन्तम् सम्पूज्यमानम् सतताम् मुनीन्द्रे सुरासुरेयक्ष महोरगाद्ये केदारमीशं शिवमेकमीडे बाबा श्री